गृहीतमिष्टापूर्ते समशीर्षेथामयं च। छ त्यहाँ मजाले टाइम त दिनै पऱ्यो। ॐ ऐतैत्मात्मजातवेदतेने देशो चेत वर्धया चास्मान् वर्धया पशुभिर्वंशे नाम्नान्धेन समेधहि स्वाहा। जातवेदते नमः। अर्को पनि त्यस्तै गर फेरि, पहिला चोप अनि घिउ त्यही खसाल, त्यसपछि गरेर माथि गर है ल। और दोनो गरौँ। तपाईँ आफ्नो कार्यक्रम गर्नुहोस्। ॐ तान्त्वा समुद्रकीर्तन पर्यायमसि दुरक्षोचार्यरिष्ठये स्वाहा। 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 ॐ ऐतैत्मात्मजातवेदतेने देशवदच चे। ठिक छ, ठिक छ। यहाँदेखि सुरु गरे। स्वाहा इदं सम इदं नमः स्वाहा इदं प्रजापत इदं नमः इदम् इन्द्र इदं नमः। ॐ सूर्य ॐ ज्योतिर्सूर्य सूर्य ज्योतिर् स्वाहा। ॐ सजुदरेण सविता सजुदसेन्द्रवता ॐ हृदय प्रणाय स्वाहा। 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 ॐ विश्वानि देव सवितार दोरितानि पराशुभ यदभद्रं तन्नाशिव स्वाहा। ॐ अभिनय सुपतराय अस्मान् विश्वानि देव वयुनानि विद्वान् यो देशमञ्जुरामेण वैष्ठान्ते नम विधेम स्वाहा। ॐ अग्नि ज्योति ज्योतिराग्नि स्वाहा। ॐ अग्नि ज्योति स्वाहा। अब म लाग्यो। ॐ स्वाहा। यो मस्तनवस्तु पनि श्याम पटरै राम स्वाहा। स्वाहा इदमिन्द्र इद नमो इदमुनिव विद्य विद नमो। अब यो स्वाहा। धीमहि धियो यो नः प्रचोदयात् स्वाहा। स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् सुगन्धिं पुष्टिवर्धनं रवरकुमिव बन्धना मृत्योर्मोक्षीय मामृतात् स्वाहा। सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मोक्षीय मामृतात् स्वाहा। पूजनीय प्रभु हमारे सत्य को धारण करे दिग रचाए यज्ञ पर उपकार को मर्यादा चला कर लाभ दे सब हरते रहे पावना मिट जाए मन से पाप अत्याचार की कामनाएं पूर्ण होवे यज्ञ से नर नारी की लाभकारी हो हवन हर प्राणधारी के सर्वत्र हो शुभ गंध को धारण किए स्वार्थ भाव मिटे हमारा प्रेम पथ विस्तार हो तक पर देख में हाथ जोड़ झुकाए मस्तक वंदना हम कर रहे नाथ करुणा रूप। शरदशतं सूर्याम शरदशतं परमरम शरदशतं विनाश्याम शरदशतं भूयस शरदशतात्। ॐ सत्य सन्तु यजमानस्य काम ॐ सबला सन्तु यजमानस्य काम ॐ गुणा सन्तु यजमानस्य काम ॐ स्वस्ति ॐ स्वस्ति ॐ स्वस्ति। स्वस्ति। ओम।